ಚುಕ್ಕ ಹಾಕೊಳ್ಳಿ ಕೇಳ್ಬೇಕು. सर्वेभ्यो नमांसि। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यं सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव। पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। तपस्वाध्यायशुश्रूषा कृष्णपूजारतं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट्चक्रवर्तिनम्। मम ध्वनिः श्रूयते खलु? श्रूयते। वेदवेदान्त अध्ययनशोधसंस्थानं नवदेहली, संस्कृतभारती उत्तरक्षेत्रम् इत्येतयोः संस्थयोः संयुक्ततत्त्वावधाने 12 मासात्मकः अयं ज्ञानयज्ञः श्रीमद्भागवतानुसन्धानम् इति शीर्षकेण प्रचलति इति उपस्थिताः भवन्तः सर्वे प्रायः जानन्त्येव। तत्र इदं 6ठं सत्रं। सत्रे चास्मिन् 4 दिवसेषु 6ठस्कन्धस्य सारांशः अस्माभिः श्रुतः। अस्माभिः अयमपि एकः विचारविशेषः अत्र कृतः। प्रतिसत्रं 4 दिवसेषु स्कन्धस्य समग्रः सारांशः श्रोतव्यः। अपि च पञ्चमे दिने एकं भागवतम् अधिकृत्य विशेषव्याख्यानं भवेत् इति। पुनरपि सप्तमे दिने अर्थात् मासस्य सोमवासरे सत्रस्य प्रारम्भः भविष्यति। 4 दिवसेषु स्कन्धस्य सारांशः, पञ्चमे दिने एकं विशेषव्याख्यानं, 6ठं दिनं विहाय सप्तमे दिने एका परीक्षा क्रियते। आन्लैन् माध्यमेन एका परीक्षा क्रियते। तत्र MCQs प्रश्नपत्रिका तत्र आन्लैन् माध्यमेन दीयते। बहवः जिज्ञासवः, प्रायः प्रतिसत्रं शताधिकाः जनाः अत्र भागं गृह्णन्ति। अधुनापि कलौ युगे एतादृशाः आसक्ताः जनाः सन्ति इति नितराम् आनन्दम् अनुभवामः। अपि च संस्कृतमाध्यमेन एतद् ज्ञानसत्रं प्रचलति। प्रश्नपत्रिकापि संस्कृतमाध्यमेनैव भवति। तथापि सुरभारती समाराधकाः एतादृशाः जनाः अद्यापि अस्मासु विराजन्ते इति जन्म अस्माकं धन्यं मन्यामहे। इदानीम् अस्मिन् 6ठे सत्रे विशेषव्याख्यानाय उपस्थितः अस्ति विपश्चितपश्चिमः विजयसिंहः। अयं महोदयः बेङ्गलूरुनगरस्थे प्रातस्मरणीयैः विश्वेशतीर्थ श्रीचरणैः संस्थापिते पूर्णप्रज्ञ विद्यापीठे 12 वर्षं यावत् अधीतविद्यः। विशिष्य न्याय वेदान्तयोः अस्य विदुषः गतिरस्ति। अस्मद्गुरुचरण
व्याख्यानानां विश्वेशतीर्थश्रीचरणानां प्रियः अन्तेवासी। अपि च अस्माकं संस्कृतक्षेत्रे विशिष्य दक्षिणभारते अस्माभिः दृष्टः प्रतिदिनं स्मर्यते विद्वत्तल्लजः बन्नञ्जय गोविन्दाचार्य महोदयवर्यः, येन च बहूनि व्याख्यानानि विरचितानि। अधुना व्याख्यानम् इत्यस्य अर्थः अपरस्यां भाषायाम् अनुवादः। अपरस्यां भाषायाम् यदि अनुवादः क्रियते तद् व्याख्यानम् इति अधुना काले जनाः व्यवहरन्ति। किन्तु अयं विद्वत्तल्लजः बन्नञ्जय गोविन्दाचार्य महोदयः आचार्य मध्वाचार्य विरचित भाष्यस्य संस्कृतवाण्या संस्कृतभाषया व्याख्यानमकरोत्। तादृशस्य विद्वत्तल्लजस्य अन्तेवासी तदभिप्रेतः विद्वान् विचारविचक्षणः। किं वा वक्तुं शक्नोमि अस्य विदुषः विषये। वयसा तु युवा दृश्यते, किन्तु अत्यन्तं ज्ञानी वर्तते। न केवलम् अस्मत्परिचितासु भाषासु प्रावीण्यं वर्तते, वैदेशिकास्वपि भाषासु अस्य विदुषः प्रावीण्यं वर्तते। तादृशः विद्वान् अस्माकं सौभाग्येन अद्य उपस्थितोऽस्ति। अतः तस्य विदुषः चरणनलिनयोः साष्टाङ्गपातं प्रणमन् उभयोः संस्थयोः पक्षतः एवं उपस्थितानां समेषां श्रोतॄणां च पक्षतः वाक्कुसुमानि समर्पयन् अहं स्वागतं व्याहरामि। एवमेव अत्र ये सुरभारती समाराधकाः श्रीमद्भागवत पानामृत श्रीमद्भागवतामृतपान पिपासवः जनाः समुपस्थिताः अन्तर्जालमञ्चे, सर्वेभ्यः भवद्भ्यः मदीयानि वाक्कुसुमानि वितरन् स्वागतं व्याहरामि। अनुरुन्धे विशेषव्याख्यानाय तत्र भवन्तं विजयसिंहमहोदयम् आरम्भं करोतु कृपया। मातरं मे मातरिष्वन्न पितरतुलगुरो भ्रातरिष्टाप्तबन्धो स्वामिन् सर्वान्तरात्मन् अजरजरयितर्जन्ममृत्यामयानां गोविन्दे देहि भक्तिं भवति च भगवन्नुर्जितां निर्निमित्तां निर्व्याजां निश्चलां सद्गुणगणभरितां शाश्वतीं देवभक्तिम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो ग्रन्थमुदीरये। विजानताम् अवित्तस्य मध्वस्य जगति गुरोः पूर्वाचार्यमहिष्ठानाम् इयं प्रणतिमालिका। विश्वेशतीर्थगुरुभ्यो नमः। गोविंद गुरुभ्यो नमः। देहलीस्थः ज्येष्ठः धनञ्जयः एतं विषयमधिकृत्य व्याचक्ष्व इति माम् आदिशत्। तदादेशेन व्याख्यानाय प्रवृत्तः। व्याख्यानस्य विषयः भारतार्थ निर्णेयं वा भागवतं, भागवत निर्णेयं वा भारतम् इति। शुकाचार्यः सदाशिवस्य अवतारभूत इति सर्वेपि जानन्ति। यं प्रव्रजन्तमनुपेतमपेतकृत्यम् इत्यत्र शुकाचार्यस्य सदाशिवत्वं स्फुटम्। तत्र सदाशिवः
पंचमुखः ध्येयः पंचमुखो रुद्रः इति तंत्रशास्त्रे प्रसिद्धिः। शुकाचार्य प्रोक्तस्य भागवतस्यापि पंचमुखत्वं वर्तते इति मध्वः अवादीत्। प्रथम श्लोक व्याख्याने प्रवृत्तः मध्वः एवं उवाच। न स्वतः परंतु वेदव्यासोक्तमेव प्रमेयम् उल्लिलेख। तदेवं वर्तते। अर्थोऽयं ब्रह्मसूत्राणां भारतार्थ विनिर्णयः गायत्री भाष्य रूपोऽसौ वेदार्थ परिबृंहितः पुराणानां साररूपः साक्षात् भगवतोदितः इति। अर्थोऽयं ब्रह्मसूत्राणामिति प्रथमं मुखं, भारतार्थ विनिर्णय इति द्वितीयं, गायत्री भाष्य रूपोऽसौ इति तृतीयं मुखं भागवतस्य, वेदार्थ परिबृंहितः इति वेदार्थ परिबृंहितत्वं चतुर्थं, पुराणानां साररूप इति पंचमम्। एवं सदाशिव इव भागवत ग्रंथोपि पंचमुखः। यथा सदाशिवः पंचमुखः मनोमानी भगवन्तं प्रति अस्मान् नयति, तथा शुकप्रोक्तः भागवत ग्रंथोपि पंचमुखः भगवन्तं प्रति नयति। अतएव विशिष्य भागवतमिति नाम। भगवतः संबंधी इति। सर्वाणि खलु पुराणानि भागवतानि भगवत् संबंधीनि, विना भगवन्तं न किमपि ब्रुवन्ति पुराणानि। तथापि विशिष्य एतस्य ग्रन्थस्य भागवतमिति नाम। यद्यपि सात्वत संहिता इति अन्यदपि नाम वर्तते, तथापि सात्वत संहिता इति नाम अपरिचितं, सर्वैः अज्ञातं, भागवतमित्येव प्रसिद्धं। कुत इति चेत् अनितर साधारणतया भगवन्तं प्रति ब्रूते इदं पुराणम् इति भागवतस्य भागवतत्वम्। तत्र अर्थोऽयं ब्रह्मसूत्राणामिति जन्माद्यस्य यतोऽन्वयादितरतः इति आद्येन अति जगति बद्धेन पद्येन ज्ञायते। जन्माद्यस्य यतः समन्वयात् इत्यादीनि सूत्राणि विवृणोति अयं श्लोकः इति। तत्र तत्र भागवत ब्रह्मसूत्रयोः एकार्थतां वयं द्रष्टुं क्षमाः। अथ च भारतार्थ विनिर्णयः इति। अत्र समस्या भारतार्थः भागवतेन निर्णीयत इति वा, भारतार्थ एव निर्णयः भागवत प्रमेय जातस्य इति वा इति प्रश्नः। तत्र कथं निर्वक्तव्यमिति आधुनिको विषयः, अधुना प्रवर्तमानः विषयः। अथ च गायत्री भाष्य रूपः, गायत्र्यां भगवदवताराः सर्वे वर्णिताः, व्याहृत्या च उक्ताः भगवद्गुणाः भागवते प्रतिपादिताः। भूः भुवः सुवः इति। भूर्भुवस्वः। भूः इत्युक्ते
सर्वगुणपूर्णः भुवः इत्युक्ते भूतिवरः भुवः इति भणितं सुवः सुखेन श्रेष्ठः वरः सुवः इति भूः भुवः सुवः इति व्याहृतित्रयेण भणितं भगवद्गुणजातं भागवतं ब्रूते प्रपञ्चयति च अत एव गायत्री भाष्यरूपः इति अथ च धीमहि इति इत्येवं गायत्री भाष्यरूपत्वं स्फुटमस्माभिरनुभूयते अथ च वेदार्थपरिबृंहितः इति वेदस्य सारभूतः पुरुषसूक्त इति प्रथितः वेदस्य सारः पुरुषसूक्तं त्रिवर्गात्मकं पुरुषसूक्तं भागवतं व्याख्याति भागवत ग्रंथे द्वितीयाध्याये द्वितीयस्कन्धे पुरुषसूक्त भाष्यं दृश्यते पुरुषसूक्त व्याख्यानं दृश्यते तत्र तत्र अनेकानि वेदवाक्यानि व्याख्यातानि इति स्फुटम् इदं चक्षुष्मताम् अथ च पुराणानां साररूपः इति सर्वाणि पुराणानि 17 पुराणानि यत् ब्रुवन्ति तत्सर्वं संकलय्य समाधिना ब्रवीति भागवतम् अतएव पुराणानां साररूपत्वं भागवतस्य इत्येवं भागवतस्य पंचमुखत्वं ज्ञातम् इदानीं तत्र द्वितीय मुखस्थानभूतस्य भारतार्थ विनिर्णय इति प्रमेयस्य व्याख्याने वयं प्रवृत्ताः भगवतः अनुग्रहः अस्तु पूर्वे गुरवः अस्मान् अनुगृह्णन्तु प्रमेयमिदं प्रपञ्चयितुम् तत्र कुतः भारतार्थ विनिर्णयः इति वक्तव्यम् इति प्रश्नः कुत इति चेत् न वयम् एककर्तृकयोः ग्रन्थयोः समन्वयं वा सम्बन्धं वा द्रष्टुम् अपेक्ष्यामः कुत इति चेत् कालिदास कर्तृकयोः अभिज्ञान शाकुन्तल माळविकाग्निमित्रयोः सम्बन्धं द्रष्टुं कुतो वयं क्षमा भवेम विवक्षा वा कुतः स्यात् ग्रन्थयोः एतयोः सम्बन्धः भवेदिति तथा भागवतमेव अन्यद् ब्रवीति भारतम् अन्यद् ब्रवीति वेदाः अन्यद् ब्रुवन्ति तत्र का परिदेवना यदि न वदति चेत् तत्र का परिवेदना इति प्रश्नः प्रश्नमेतं भगवान् वेदव्यास एव परिजहार गतिसामान्यात् इति गतीनां वेदादिग्रन्थजन्य ज्ञानानां सामान्यं समान विषयकत्वमित्यर्थः तत्र तत्र उपनिषत्स्वपि सर्वे वेदा यत् पदमामनन्ति इति इतिहास पुराण पंचमो वेदानां वेदः इति अतः एते सर्वे पौरुषेयाः अपौरुषेयाश्च ग्रन्थाः भगवन्तं वर्णयितुं प्रवृत्ताः तत्र अस्माभिः अवश्यं समन्वयः ज्ञातव्य एव
अतः भारतार्थ विनिर्णयः इति अथ च ग्रंथ पंचक संबंधश्च अस्माभिर्ज्ञातव्यः। भारतार्थ विनिर्णयः इति सर्वाणि पुराणानि भारतं प्रशंसन्ति। भविष्योत्तर पुराणं वा भवतु, मार्कण्डेय पुराणं वा भवतु, विष्णु पुराणं वा भवतु, सर्वाणि इमानि पुराणानि भारतं प्रशंसन्ति, भागवतं च। भागवते भारतस्य प्रशंसा न विद्यते, भारते भागवतस्यापि प्रशंसा न विद्यते। सर्वाणि पुराणानि भागवतं प्रशंसन्ति, भारतं प्रशंसन्ति, परन्तु भारते वा भागवते वा अन्येषां पुराणानां प्रशंसा न विद्यते। उत परस्पर प्रशंसापि न वर्तते भागवत भारतयोः। कथं वयं वदेम भारतार्थ विनिर्णयः इति प्रश्नः। अथ च भारते स्वप्रशंसा वर्तते। धर्मे च अर्थे च कामे च मोक्षे च पुरुषर्षभा यदि हास्ति तदन्यत्र यन्ने हास्ति न तत्क्वचित् इति न कुत्रचित् इति भारते स्वस्यैव भारतस्य प्रशंसा वर्तते। भागवते च निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रव संयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः इति तत्र वर्तते। कथं वयं भारतार्थ विनिर्णयः इति वक्तुं शक्नुमः। अथ च सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः किं शुश्रूषुभिस्तत्क्षणात् इति अन्यानि पुराणानि वा अन्ये वा ग्रन्थाः भागवतोक्तं न वदन्ति, भागवतवत् न समर्थाः इत्येव दृश्यते, नान्यथा। यदि भारतोक्तं स्वप्रशंसनं सत्यं तर्हि भागवते किमिति अतृप्तिः वेदव्यासेन अन्वभूयत इति भण्यते। भागवते दृश्यते वेदव्यासः सर्वाण्यपि पुराणानि विरचय्यापि न सन्तुष्टः संतृप्तः। भागवतमपि भारतमपि दृष्ट्वा न तृप्तः। अधुनापि मया किमपि कर्तव्यं वर्तते इत्येव अतृप्तिरासीत्। तथा हि तत्र अथापि बत मे देह्यो ह्यात्मा चैवात्मना विभुः असंपन्न इव भाति ब्रह्मवर्चस्य सत्तमः इति तस्य अतृप्तिः स्फुटं व्यक्ता। कथं वयं वदेम भारतार्थ विनिर्णयः इति। अथ च किं वा भागवता धर्माः न प्रायेण निरूपिताः प्रिया परमहंसानां त एव हि अच्युत प्रियाः भगवद्गुणाः न स्फुटं भवता उक्ताः अतएव भवतः अतृप्तिः इति नारदेन भणितम्। तर्हि
भारते भगवद्गुणाः न प्रायेण निरूपिताः। यथा तृप्तिर्भवति तथा नोक्ताः इत्येव अर्थः भवति। एवं अर्थतः सिद्धिर्भवति। एवं ग्रंथयोः द्वयोः संबंध एव न भवति। भारते भागवत प्रशंसा न विद्यते, भारते भागवत प्रशंसा न विद्यते, एवं परस्पर प्रशंसा न विद्यते। इतरेषु पुराणेषु वर्तते, परन्तु इतराणि पुराणि सर्वाणि पुराकृतानि, पूर्वं कृतानि इतराणि पुराणानि, तदनन्तरं भारतं कृतं, चरमतया भागवतं कृतं। भविष्यति भवतः भविष्यति काले भविष्यतः पुराणस्य प्रशंसा अन्यैः पुराणैः क्रियते इति चित्रम्। अहो आश्चर्यावहम्। अत्र अनेके संशयाः भवन्ति। यदि वयं वदेम वेदव्यास एव अन्यः, वेदव्यास इति पदव्याः नाम, एकः वेदव्यासः भारतं निर्मिमाय, अपरः वेदव्यासः भारतं विरचयामास, अपरश्च वेदव्यासः पुराणानि, बादरायणस्तु सूत्राणि प्रणिनाय। तर्हि को दोषः? अनेके वेदव्यासाः सन्ति, वेदव्यास इति पदव्याः नाम इति पाश्चात्यरीत्या वक्तुं प्रभवामश्चेत् वयं निश्चिन्ता भवेम, न तत्र चिन्ता। परन्तु सर्वाणि पुराणानि मया रचितानि, भारतञ्च मया रचितम् इति भागवते भणितम्। एषा समस्या। अथ च प्रश्नः आसीत्, पूर्वं प्रश्नः मनसि प्रवृत्तः। एककर्तृकयोः ग्रन्थयोर्द्वयोर्वा एककर्तृकाणां वा ग्रन्थाणां वा मध्ये अन्तःसम्बन्धः किमिति गवेष्यते। निश्चिन्ततया आस्यतां नाम सग्रन्थः तेन पथा प्रवर्तते, एष ग्रन्थः एतेन पथा प्रवर्तते। न तत्र परस्पर साङ्गत्यपेक्षा, न तत्र परस्पर संबंधापेक्षा। यथा ओशो इत्यादीनां परस्परं वचस्येव न संबंधः, किमिति ग्रन्थेषु संबंधः अन्विष्यते इति सर्वे प्रश्नाः अस्मान् आस्कन्दन्ति। तदानीं मध्व आजगाम। वेदव्यास एक एव। वेदव्यासाः बहवः सन्ति, परन्तु पुराणरचनाकारः भारतरचयिता एक एव वेदव्यासः। अन्येपि वेदव्यासाः भवन्ति। यथा भाविनी द्वापरे अश्वत्थामापि वेदव्यासो भवति, परन्तु भारतं न प्रणेष्यति। भारतस्य शुद्धान् पाठान् उद्धरिष्यति केवलम्। वेद विभागं तनुते, परन्तु भारतं न रचयति। भारतकर्ता न भवति।
ಭಾರತ ಶುದ್ಧ ಪಾಠಾನಾಂ ಪ್ರಣೇತಾ ಭವತಿ. ಶುದ್ಧ ಪಾಠಾನಾಂ ಉದ್ಧಾರಃ ಅನೇನ ಅಶ್ವತ್ಥಾಮ್ನಾ ಭವತಿ. ಅತಯೇವ ಕೋಹ್ಯನ್ಯ ಪುಂಡರೀಕಾಕ್ಷಾನ್ ಮಹಾಭಾರತ ಕೃತ್ ಭವೇದಿತಿ. ಮಹಾಭಾರತ ಕರ್ತಾ ವೇದವ್ಯಾಸ ಏವ ಭಗವಾನ್ ನಾನ್ಯಃ ಇತಿ ಪುರಾಣೇಷು ಭಣಿತಃ ನ ಕುತ್ರಾಪಿ. ಈದೃಶೀಷು ಸಮಸ್ಯಾಸು ವರ್ತಮಾನಾಸು ಮಧ್ವ ಆಜಗಾಮ ಸಬ್ರವೀತಿ ವೇದವ್ಯಾಸೇನೈವ ಆಜ್ಞಪ್ತೋಹಂ ಮಹಾಭಾರತ ತಾತ್ಪರ್ಯಂ ಚಕರ. ವೇದವ್ಯಾಸೇನೈವ ಆಜ್ಞಪ್ತಃ ಅಹಂ ಭಾರತ ತಾತ್ಪರ್ಯ ನಿರ್ಣಯಂ ಪ್ರಣೀತವಾನ್ ಇತಿ. ಅತಃ ಸ ಏವಂ ಬ್ರವೀತಿ. ಅತ್ರ ಅನೇಕೆ ಯೇ ಪ್ರಶ್ನಾಃ ಪೂರ್ವಂ ಮನಸಿ ಉತ್ಥಿತಾಃ ತೇಷಾಂ ಕ್ರಮೇಣೈವ ಉತ್ತಾರಂ ಪಶ್ಯೇಮ. ಸ್ತ್ರೀಶೂದ್ರ ಬ್ರಹ್ಮಬಂಧೂನಾಂ ತ್ರಯೀನ ಶ್ರುತಿ ಗೋಚರ ಕರ್ಮಶ್ರೇಯಸಿ ಮೂಢಾನಾಂ ಶ್ರೇಯ ಏವಂ ಭವೇದಿಹ ಇತಿ ಭಾರತಮಾಖ್ಯಾನಂ ಕೃಪಯಾ ಮುನಿನಾ ಕೃತಮಿತಿ ವೇದವ್ಯಾಸಃ ಸ್ವಾತ್ಮಾನಮೇವ ಬ್ರವೀತಿ. ಮಯಾ ತು ಪಾಮರಾಣಾಂ ಜನಾನಾಂ ಕೃತೆ ಮಹಾಭಾರತಂ ರಚಿತಮಿತಿ. ವೇದವಿದಃ ವಿದ್ವಾಂಸಃ ಕಿಂ ನ ತತ್ ಪಠೇಯುಃ ನೈವ. ಅತ್ರ ಸ್ಕಾಂದೆ ಏವಂ ಸಮಾಧಿರ್ವರ್ತತೆ. ಭಾರತಂ ಬ್ರಾಹ್ಮಣಾದೀನಾಂ ವೇದಾರ್ಥ ಪರಿವಿತ್ತಯೇ ತದೇವ ವೇದಸ್ತ್ವನ್ಯೇತಾಂ ನರ್ತೆ ತತ್ ಕಸ್ಯಚಿತ್ ಸುಖಮಿತಿ. ಯೇ ವೇದಂ ಪಠಿತುಂ ಸಮರ್ಥಾಃ ವೇದಾರ್ಥ ಚಿಂತನೆ ಸಮರ್ಥಾಃ ತೇಷಾಂ ಮಹಾಭಾರತಂ ವೇದವ್ಯಾಖ್ಯಾನತಯಾ ವಿರಾಜತೆ. ಯೇ ನ ಶಕ್ನುವಂತಿ ವೇದಾರ್ಥಂ ಚಿಂತಯಿತುಂ ತೇಷಾಂ ಕೃತೆ ಮಹಾಭಾರತಮೇವ ವೇದಃ. ಅತಃ ಮಹಾಭಾರತಸ್ಯ ಮಹಿಮಾ ಅನತಿಕ್ರಮಣೀಯಃ. ಅಥ ಚ ವೇದವ್ಯಾಸಃ ತೃಪ್ತಿಂ ನಾನ್ವಭೂತ್. ವೇದವ್ಯಾಸಸ್ಯ ತೃಪ್ತಿರ್ನಾಸೀತ್ ಇತಿ ಖಲು ಮನ್ಯತೆ. ಭಾಗವತೆ ತದ್ಭವತಿ. ತರ್ಹಿ ಏವಂ ಪ್ರವೃತ್ತಸ್ಯ ಸದಾ ಭೂತಾನಾಂ ಶ್ರೇಯಸ್ಯ ದ್ವಿಜಾಃ ಸರ್ವಾತ್ಮಕೇನಾಪಿ ಯದಾ ನಾತುಷ್ಯದ್ ಹೃದಯಂ ತತಃ ಇತಿ. ಭಾಗವತ ಪ್ರಣಯನೆ ಹೇತುಃ ಕಃ ಇತ್ಯುಕ್ತೆ ಅತೃಪ್ತಿರೇವ ಕಾರಣಂ ಅತೃಪ್ತಿರೇವ ನಿದಾನಮಿತಿ. ಸರ್ವಾತ್ಮಕೇನಾಪಿ ಯದಾ ನಾತುಷ್ಯದ್ ಹೃದಯಂ ತತಃ ನಾತಿ ಪ್ರಸನ್ನ ಹೃದಯಃ ಸರಸ್ವತ್ಯಾಸ್ತಟೇ ಶುಚೌ ವಿತರ್ಕಯನ್ ವಿವಿಕ್ತಸ್ಥಃ ಇದಂಚೋವಾಚ ಧರ್ಮವಿತ್ ಇತಿ. ಅತ್ರ ಶ್ಲೋಕೆ ಸರ್ವಾತ್ಮಕೇನಾಪಿ ಯದಾ ನಾತುಷ್ಯದ್ ಹೃದಯಂ ಇತಿ. ಅತ್ರ ಅತೋಷಃ ಅನಲಂ ಬುದ್ಧಿಃ ಅತೃಪ್ತಿಃ. ಶ್ರುತ್ವಾ ಕಥಾಂ ನ ತುಷ್ಯಾಮಿ ಹರೇರವ್ಯಕ್ತ ಕರ್ಮಣಃ ಇತಿ ಮಾತ್ಸ್ಯೇ ಇತಿ ತೋಷ ಶಬ್ದಸ್ಯ ತೃಪ್ತ್ಯರ್ಥತ್ವಂ ವ್ಯಾಸೇನೈವ ಭಣಿತಂ ಮಧ್ವ ಉಲ್ಲಿಲೇಖ. ಶ್ರುತ್ವಾ ಕಥಾಂ ನ ತುಷ್ಯಾಮಿ ಇತ್ಯುಕ್ತೆ ಹರೇಃ ಕಥಾಂ ಶ್ರುತ್ವಾ ನ ಸಂತೋಷಮನ್ವಭೂವಮಿತ್ಯರ್ಥಃ. ಕಿಂ ತರ್ಹಿ ನ ತೃಪ್ತಿಃ ಸಂಜಾತಾ. ಇತೋಪಿ ಶ್ರಾವ್ಯಮಾಸೀತ್ ಇತೋಪಿ ಶ್ರವಣಂ ಅವಶ್ಯಕಮಾಸೀದಿತ್ಯೇವ ಅರ್ಥಃ. ತಥಾ ಅತ್ರಾಪಿ ಭಗವದ್ಗುಣಾನ್ ಉಕ್ತ್ವಾ ನ ತೃಪ್ತಿಃ ಇತೋಪಿ ಭಗವದ್ಗುಣಾಃ ವಕ್ತವ್ಯಾಃ ಇತ್ಯರ್ಥಃ. ಅಪ್ರಸಾದಶ್ಚ ಸೈವ ಕಪ್ರಸನ್ನೋ ಭವೇತ್ ದಿವ್ಯಾಂ ಕಥಾಂ ಶೃಣ್ವನ್ ಹರೇ ಪರಾಮಿತಿ. ಅತಃ ಅತೃಪ್ತಿಃ ಭಾರತ ವಿಷಯಿಕಿ
ಭಗವದ್ಗುಣ ಅನಂತ್ಯ ನಿಮಿತ್ತ ಭಗವದ್ಗುಣಾಃ ಅನಂತಾಃ ವರ್ತಂತೆ ಇತ್ಯೇವಾರ್ಥಃ. ಅಥ ಚ ಭಗವದ್ಗುಣಾಃ ಅನಂತಾಃ. ವಸ್ತುತಃ ಮಹಾಭಾರತೆ ರಸಾಸ್ವಾದನ ಲೋಲುಪೈಃ ಜನೈಃ ಭಗವದ್ವಿಷಯಾಃ ಉಕ್ತಯ ಏವ ನ ಲಕ್ಷ್ಯಂತೆ. ಮಹಾಭಾರತೆ ಸರ್ವೇ ಕಥಾರಸಾಸ್ವಾದೇನೈವ ತೃಪ್ತಾಃ ಭವಂತಿ. ಮಹಾಭಾರತಸ್ಥ ಅಧ್ಯಾತ್ಮಾರ್ಥಃ ಕಃ ಇತಿ ನಿರ್ಣೇತುಂ ನ ಪ್ರಭವಂತಿ. ಕಥಾ ಸಂವಿಧಾನಂ ತಥಾ ವರ್ತತೆ. ಅತಃ ಮಹಾಭಾರತೆ ಭಗವದ್ಗುಣಾಃ ಉಕ್ತಾಃ ತದೇವ ಸ್ಕಾಂದೇ ಭಣ್ಯತೆ. ಯಥಾ ತು ಭಾರತೆ ದೇವಃ ನ ತಥಾ ಅನ್ಯೇಷು ಕೇಷುಚಿತ್ ಉಚ್ಯತೆ ನ ತಥಾಪೀಶಂ ಜಾನಂತ್ಯಜ್ಞಾ ಜನಾರ್ದನಂ ಇತಿ. ಭಾರತೆ ಪರಮಾತ್ಮನಃ ಸರ್ವೇ ಗುಣಾಃ ಪ್ರೋಕ್ತಾಃ ಸರ್ವಾಣಿ ಚ ರೂಪಾಣಿ ಪ್ರೋಕ್ತಾನಿ. ಅತಏವ ಹಿ ಅತ್ಯಂತಂ ಪುರಾತನಮಪಿ ನೂತ್ನಂ ಪ್ರಮೇಯಂ ನೂತ್ನಃ ಪ್ರಮೇಯಃ ಆವಿಷ್ಕೃತಃ. ಪುರಾತನೋಪಿ ನೂತನ ಏವ ಪ್ರಮೇಯಃ ಆವಿಷ್ಕೃತಃ ಆಚಾರ್ಯೇಣ. ಭಾರತಂ ನನು ಶತಾರ್ಥಮಪಿ ಸ್ಯಾತ್ ವೈಷ್ಣವಂ ಪದಸಹಸ್ರತಯಂ ಹಿ ಇತಿ. ವೇದೆ ಸರ್ವತ್ರ ತ್ರಯಃ ಅರ್ಥಾಃ ವರ್ತಂತೆ. ಭಾರತೆ ಪ್ರತಿಶ್ಲೋಕಂ ದಶ ಅರ್ಥಾಃ ವರ್ತಂತೆ. ವಿಷ್ಣು ಸಹಸ್ರನಾಮನಿ ಅಥವಾ ವಿಷ್ಣು ಸಹಸ್ರನಾಮ ಸ್ತೋತ್ರೆ ಪ್ರತಿ ನಾಮ ಶತಮರ್ಥಾಃ ವರ್ತಂತೆ ಇತಿ. ನೂತನೋಯಂ ಪ್ರಮೇಯಃ ನ ಕೇನಾಪಿ ಪೂರ್ವಂ ಆವಿಷ್ಕೃತಃ ತದಾವಿಷ್ಠಕಾರ ಆಚಾರ್ಯೋ ಮಧ್ವಃ. ಪರಂತು ಅಜ್ಞಾಃ ನ ತಥಾಪಿ ಈಶಂ ಜಾನಂತಿ. ಕುತ ಇತಿ ಚೇತ್ ಕಥಾಸ್ವಾದನ ಲೋಲುಪಾಃ ಅಲಂಕಾರ ಪರಾಃ ಪರಮಾತ್ಮನಃ ಗುಣಾನ್ ನ ಜಾನಂತಿ. ಅತಃ ಅಥ ಚ ನಾರದಾಯ ಯಶಃ ದಾತುಂ ಸಂಕಲ್ಪಯಾಮಾಸ ವ್ಯಾಸಃ. ನಾರದಃ ಉಪದಿಶತೀವ ತಚ್ಛ್ರುತ್ವಾ ಭಾಗವತಂ ವ್ಯಾಸಃ ರಚಯತೀವ ಅಸ್ಮಾಭಿರ್ದೃಶ್ಯತೆ. ಅಥ ಚ ಯಥಾ ಧರ್ಮಾದಯೋ ಹ್ಯರ್ಥಾಃ ಮುನಿವರ್ಯಾನುವರ್ಣಿತಾಃ ನ ತಥಾ ವಾಸುದೇವಸ್ಯ ಮಹಿಮಾ ಹಿ ಅನುವರ್ಣಿತಃ ಇತಿ ಭಣಿತಂ ಭಾಗವತೆ ಸತ್ಯಂ. ಧರ್ಮಾದಯಃ ಅರ್ಥಾಃ ಭಾರತೆ ಅನುವರ್ಣಿತಾಃ ಪರಂತು ವಾಸುದೇವಸ್ಯ ಮಹಿಮಾ ನ ಅನುವರ್ಣಿತಃ ಇತ್ಯಸ್ಯ ಭಾರತೆ ನ ಉಕ್ತಾಃ ಇತಿ ನ. ಭಾರತೆ ಉಕ್ತಾಃ ಪರಂತು ನ ಪೂರ್ಣಮುಕ್ತಾಃ ಇತಿ. ಧರ್ಮಾದೀನಾಂ ಅಲ್ಪಕಥನೇನ ಪೂರ್ತಿಃ ನ ವಾಸುದೇವ ಮಹಿಮ್ನಃ ಅಧಿಕಥಿತಸ್ಯಾಪಿ. ಇಯಮೇವ ಆಕೂತಿಃ ಇತಿ ಆಚಾರ್ಯಃ ನಿರ್ಣಿನಾಯ. ತರ್ಹಿ ಭಾರತಂ ನಿರ್ಣಾಯಕಂ ವಾ ನಿರ್ಣೇಯಂ ವಾ ಕುತ ಇತಿ ಚೇತ್ ಬಹುವ್ರೀಹಿ ಸಮಾಸಃ ಕಥಮಪಿ ವ್ಯಾಖ್ಯಾತುಂ ಶಕ್ಯಃ ಕಥಮಪಿ ಶಕ್ಯ ವ್ಯಾಖ್ಯಾಃ. ಲೋಕನಾಥ ಶಬ್ದವತ್ ಲೋಕಃ ನಾಥಃ ಯಸ್ಯ ಸ ಲೋಕನಾಥಃ ಭವತಿ. ಭಿಕ್ಷುಕೋಪಿ ಲೋಕನಾಥಃ ಪ್ರಭುರಪಿ ಲೋಕನಾಥಃ. ಕುತ ಇತಿ ಚೇತ್
लोकस्य नाथः। एवं बहूनि पदानि यत्र संगतानि तत्र कथमपि व्याख्यातुं शक्यते। को निर्णयः? अस्य पदस्य एवमेव अर्थश्चिन्तनीयः इत्यत्र प्रकरणं वा व्याख्यानं वा निर्णायकं भवति। भवतु इदानीं कथं भारतार्थविनिर्णयः? भारतार्थेन भागवतं निर्णेयं भवति, भागवतार्थेन भारतमपि निर्णयं भवति, उभयथापि भवति। अयमेव वेदव्यासस्य भावः। तत् कथमिति वयं इदानीं पश्येम। अश्वत्थाम्नः प्रसङ्गः भागवते प्रथमस्कन्धे दृश्यते। तत्र अर्जुनः गत्वा अश्वत्थामानं बद्ध्वा, अश्वत्थामानं युद्धे विजित्य बद्ध्वा शिबिरम् आनिनाय। तदानीं द्रौपदी तत् पाशादिकमपनीय बन्धनात् उन्मुच्य नमस्कृत्य अर्जुनमेव उपदिदेश। द्रोणाचार्यस्य पुत्रोऽयं द्रोणवदेव माननीयः, अतः नायं वधार्हः इति। परन्तु महाभारते अन्या एव कथा श्रूयते। न तत्र शिबिरं प्रत्यानयन कथा वर्तते। भीमेन जितः अश्वत्थामा ब्रह्मास्त्रं प्रयुयोज। कृष्णेन निर्दिष्टः अर्जुनोऽपि प्रत्यस्त्रं मुमोच। उभयोः अस्त्रयोः वारणं प्रथमतः वेदव्यासश्चकार। तदनन्तरम् अर्जुन एव अस्त्रद्वयमप्युपसंजहार। एवं कथा भारते। न तत्र शिबिरानयन वार्ता भवति। अन्यतरं वा प्रमाणं ग्रन्थद्वयमप्यप्रमाणम्। केचन वदेयुः ग्रन्थद्वयमपि काल्पनिकं, ग्रन्थद्वयमपि अप्रामाणिकमिति त्यजाम इति। तन्न तर्हि किं भागवतम् अप्रमाणम्? न, भागवतमपि प्रमाणम्। भागवते वर्णितः अश्वत्थाम्नः स्वाप्नवृत्तान्तः। भारते तु जाग्रद्वृत्तान्तः चिन्तितः भणितश्च। तत् कथं वयं वदेम? पुराणानाम् आश्रयेण। स्वाप्नवृत्तान्तः किमर्थम् उक्तः? स्वप्ने खलु संस्कारः जागृति। संस्कारः जागर्ति, क्षम्यतां, संस्कारः जागर्ति। संस्कारः केन जन्यः? गुणदर्शनेन संस्कारः जन्यः भवति। द्रौपद्याः गुणचिन्तनम् अश्वत्थाम्नः एवमासीत्। द्रौपदी क्षमा सर्वस्वभूता इति। द्रौपदी विवेकिनी, मम अपराधं सहते इत्येव अश्वत्थाम्नः चिन्तनमासीत्। अश्वत्थाम्नश्च गुणदर्शनमासीत्। तदेवम् अश्वत्थाम्नः गुणदर्शनं
संस्कारतया परिणतम परिणतः संस्कारः स्वप्न कारणं संजातम् अतः अश्वत्थाम्नः आन्तरिकः वृत्तान्तः भागवतेन प्रतिपादितः न तत्र अप्रामाण्य शंका भूत् अप्रामाण्य शंका मा भूत् इति आचार्यः निर्दिशति। अथ च बहवः प्रसंगाः भवन्ति तत्र कतरं वा प्रसंगम् उल्लिखामः यतः समयः अत्यन्तं संक्षिप्तः तदापि स्थूलतया यदि वदेम वृत्तान्तकथने भारतं शरणं प्रमेयाविष्करणे भागवतं शरणं। अश्वत्थामा धृतराष्ट्रस्य प्रसंगः यद्यन्वीक्ष्यते धृतराष्ट्रः अस्मान् वञ्चयित्वा गतः इति, परन्तु आश्रममासिके पर्वणि भारते सर्वान् प्रति आभाष्य धृतराष्ट्रः क्षमाम् अभ्यर्थ्य वनं गतः इति ज्ञायते। कुत इति चेत् धृतराष्ट्रः सुतरां निर्विण्णः तदनन्तरं विरक्तिं प्राप्तः धर्मराज अनुज्ञया विना गन्तुं न समर्थ आसीत्। अतः धर्मराजानुज्ञां धर्मराजानुमतिं स्वीकृत्य वेदव्यासावलम्बेन धर्मराजं अंगीकारयित्वा गतः अयम्। तथा सति भागवते अहं विप्रलब्धः इति संजयः वदति। धर्मराजः कदाचित् धृतराष्ट्रभवनं जगाम न ददर्श राजानम् इति भागवतम्। तत्र आचार्यस्य भाष्यं मनसि विपद्भावः बभूव। प्रतिदिनं धर्मराजः युधिष्ठिरः पितृव्यस्य धृतराष्ट्रस्य गृहं गत्वा तत्र आसने धृतराष्ट्रम् अनुसन्धाय नमन्नासीत् प्रणमन्नासीत्। तदानीं मनसि तस्य विपद्भावः सञ्जातः, धृतराष्ट्रः ममार इति। तत् भागवतं ब्रवीति। अतः महाभारत विरोधेन भागवत वृत्तान्ताः न निर्णेतव्याः इत्येवम् अर्थः। प्रमेयांशे भागवतम् आलम्ब्यं भवति, तथा इतिवृत्तांशे भारतावलम्बनं भवति इति अस्य विषयस्य सारः। यथा गंगायाम् उदके एव किंचित् दक्षिणभागे प्रासादे परीक्षित स्थितः इति। यदि वृत्तान्तभागे भारतं शरणं तर्हि अयमपि विरोधः भवति इति केषाञ्चन अभिप्रायः वर्तते। तत्र अस्माभिरेवं चिन्त्यते, परीक्षित कथं मृतः। जयतीर्थ मुनिरपि प्रमेय दीपिकायां क्वचिद् वक्ति इतिहास बाध्यत्वं पुराणस्य लक्षणमिति।
पुराणस्य वृत्तान्ताः इतिहासानुरोधेन उन्नेयाः इति भवतु। तत्र इदानीं परीक्षित मरणं प्रति चिन्तनीयं। परीक्षितः मरणं कथं सञ्जातम् इत्युक्ते भारतं ब्रवीति भगवच्चिन्तनं सर्वदा आसीत् परीक्षितः। अतः सर्पदष्टिम् अनुध्यायन् सर्पागमनात् पूर्वमेव सद्गतिं जगाम इति भारते प्रतीयते, क्षम्यतां भागवते प्रतीयते। भेजे खगेन्द्र ध्वजपादमूलम् इति। परन्तु महाभारते सर्वत्र महाभारते आदिपर्वणि परीक्षितः वधप्रसङ्गः भवति। तत्र परीक्षित वधप्रसङ्गे परीक्षित मरणप्रसङ्गे तक्षकदशनानन्तरमेव मृतः इति ज्ञायते। तक्षकस्य दशनं कथं सञ्जातम् इत्युक्ते परीक्षितुन्मत्तः सञ्जातः। इदानीम् अहं सुरक्षितः, प्रासादे न कथमपि तक्षकः आगन्तुं समर्थः इति उन्मत्तवत् गायन्, उन्मत्तवत् सन्तोषमनुभवन्, आनन्दमनुभवन् फलस्थं कृमिं कञ्चित् स्वशिरसि कंधरे निधाय, तक्षका यदि भवान् तर्हि आगच्छ मां दश इति उन्मत्तवत् प्रललाप। तदानीं स कृमिरेव तक्षको भूत्वा परीक्षितं ददंश, परीक्षितम् अदशत्। अत एव सोऽयं मृतः इत्येवं। कथं चिन्तनं, कोऽयं निर्णयः? भागवतस्य वृत्तान्तनिर्णयः महाभारतेन चिन्तनीयः इत्युक्ते समस्या इयम् इति। अतः मध्वः अनुपमम् उपायनं प्रददौ, भाषात्रैविध्यं चिन्तनीयमिति। तत्र समाधिना अनुस्मर यद्विचेष्टितमिति भारतं समाधिभाषया निरूपितं। समाधिरिति चेत् यथास्थितकथनं समाधिः, दर्शनमिति चेत् परेषां दर्शनं, गुह्यमिति चेत् रहस्यतया कथनं। समाधिनानुस्मर इति समाधिभाषया भागवतं विरचय इति नारदस्य प्रार्थना। तर्हि भारतकथा तु दर्शनेन प्रवृत्ता। तत् कथं भण्यते इति चेत् मन्त्रिणः किल प्रोचुः उदङ्क आजगाम। उदङ्कस्य मनसि प्रतिकार वाञ्छा उत्कटा आसीत्। उदङ्क आजगाम, यो मह्यम् अपराध्यत तं तक्षकं घातयेयमिति तस्य संकल्पः आसीत्। तस्य मनसि द्वेषः प्रज्वलितः। तदनन्तरं जनमेजयम् आजगाम। भवतस्तातस्यापि मृतौ तक्षक एव कारणं, तत्कृते सर्पयाग क्रियताम् इत्युवाच। तदा जनमेजयः मन्त्रिणः पप्रच्छ, मम पिता कथं मृतः इति। तदानीं ते मन्त्रिणः ऊचुः, एवं सत्यं तक्षक एवं चक्रे इति। तत् मन्त्रिणां दर्शनं। ते खलु राजनीतौ सक्ताः।
अतः तेषां दर्शनम् एवमासीत्, परीक्षित् एवं चकार इति। अतः तद्दर्शनानुवादः। अथ च पंचमस्कन्धे भूगोलविषये इयन्तं विषयं भागवतानुसारेण निर्णेयम् इति निर्णयम् उवाच। इयन्तं विषयं भागवतानुसारेण सर्वत्र निर्णयः कर्तव्यः इति। तत्र उभयथापि भवति। भारतार्थविनिर्णयः इत्युक्ते भारतार्थेन विनिर्णयः अस्य पुराणस्य, भारतार्थस्य विनिर्णयः अनेन पुराणेन इति उभयथापि भवति। अथ च प्रसंगम् अन्यतमम् उदाहृत्य अहम् उपसञ्जिहीर्ष्यामि। भारते उद्योगपर्वणि इदानीन्तनपाठे सर्वे राजानः पक्षभूताः भवन्ति। केचित् दुर्योधनं जग्मुः, केचित् धर्मराजं जग्मुः। तत्र शिशुपालः न कुत्रापि पक्षे तस्थौ। कुत इति चेत् शिशुपालः न रुक्मी पाण्डवं प्रत्यागतः। अहमेव युद्धं करोमि, भवान् तूष्णीं तिष्ठतु, भवत्परतया भवत्पक्षतया इत्युक्तः इति उचिवान्। धर्मराजः तस्य गर्वातिशयं दृष्ट्वा उपेक्षां चकार, तिरश्चकार च। अथ च दुर्योधनं जगाम रुक्मी, भवतः साहाय्यं चरिष्यामि, भवत्परतः अहमेव युद्धं करोमि, भवान् तूष्णीं तिष्ठतु इति दुर्योधनेनापि उपेक्षितस्तिरस्कृतश्च आगतः। अत एव रुक्मी न युयुधे इति इदानीन्तन भारतपाठः। परन्तु रुक्मी पाण्डवानां वनवासकाले एव मृतः। यदा अनिरुद्धस्य विवाहः सञ्जातः तदानीमेव केनचित् प्रसंगेन प्रेरितः अतिवृत्तः अतिप्रवृत्तः बलरामेण हतः। इत्येवं भागवतोक्तां कथां संगृह्य भारतकथापि क्वचित् निर्णेया भवति। इत्येवं भारतार्थविनिर्णयः इतीमं विषयम् अधिकृत्य देहलीस्थधनञ्जयादेश प्रकारेण यथाशक्ति मया चिन्तितं, भवतां पुरस्तान् निवेदितम्। एवं कृतं वाग्व्यापारं भगवति वेदव्यासे मध्वे समर्पयेयम्। कृष्णार्पणमस्तु।